श्रीगणेशाय नमः। अथ श्री महामृत्युञ्जय कवच। भैरव उवाच। शृणुष्व परमेशानि कवचं मन्मुखोदितं महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं। यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमां त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरी। तदेव वर्णयिष्यामि तव प्रीत्या वरानने। तथापि परमं तत्त्वं न दातव्यं दुरात्मने। विनियोगः। ॐ अस्य श्री महामृत्युञ्जय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः श्री महामृत्युञ्जयो महारुद्रो देवता। ॐ बीजं जूं शक्तिः सह कीलकं हौमिति तत्त्वं चतुर्वर्गसाधने मृत्युञ्जय कवचपाठे विनियोगः। ॐ चन्द्रमण्डलमध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत्साध्यं मृत्युं प्राप्तोऽपि जीवति। ॐ जूं सः हौं शिरः पातु देवो मृत्युञ्जयो मम। ॐ श्रीं शिवो ललाटं मे। ॐ हौं भ्रुवौ सदा शिवः। नीलकण्ठो वतान्नेत्रे कपर्दी मे वताच्छ्रुति त्रिलोचनो वताद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटभृत् ओष्ठौ मे कृत्तिकाम्बरः। हनुं मे हाटकेशनो मुखं बटुकभैरवः। कन्धरां कालमथनो गलं गणप्रियोऽवतु। स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु। नखान्मे गिरिजानाथः पायादङ्गुलिसंयुतान्। स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम। कुक्षिं कुबेरवरदः पार्श्वौ मे मारशासनः। शर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु। शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पायात् ऊरू मेन्धकघातकः। जागरूको वताञ्जानो जङ्घे मे कालभैरवः। गुल्फौ पायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु। पादादिमूर्धपर्यन्तम् अघोरः पातु मे सदा। शिरसः पादपर्यन्तं सद्यो जातो ममावतु। रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः। पूर्वे बलविकरणो दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथो ह्युत्तरे मां मनोन्मनः। ऐशान्यामीश्वरः पायात् आग्नेयाम् अग्निलोचनः। नैरऋत्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः। ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः। दशदिक्षु सदा पातु महामृत्युञ्जयश्च माम्। रणे राजकुले द्यूते विषमे प्राणसंशये पायात् ॐ जूं महारुद्रो देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ॐ जूं सः ह्रौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभम् सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं। य इदं च पठेन्मन्त्री कवचं वार्चयेत्ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेद्युद्धं हत्वा शत्रुञ्जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः। महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात् सर्वं तत्प्रशमं याति मृत्युञ्जय प्रसादतः। धनं पुत्रान् सुखं लक्ष्मीम् आरोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवी सत्यं न संशयः। इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत्। श्रीमहामृत्युञ्जय देवार्पणमस्तु। चन्द्रमण्डलमध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत्साध्यं मृत्युं प्राप्तोऽपि जीवति। ॐ जूं सः हौं शिरः पातु देवो मृत्युञ्जयो मम। ॐ श्रीं शिवो ललाटं मे। ॐ हौं भ्रुवौ सदा शिवः। नीलकण्ठो वतान्नेत्रे कपर्दी मे वताच्छ्रुति त्रिलोचनो वताद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटभृत् ओष्ठौ मे कृत्तिकाम्बरः। हनुं मे हाटकेशनो मुखं बटुकभैरवः। कन्धरां कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु नखान्मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम। कुक्षिं कुबेरवरदः पार्श्वौ मे मारशासनः। सर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पायात् ऊरू मेन्धकघातकः। जागरूको वताञ्जानो जङ्घे मे कालभैरवः। गुल्फौ पायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्तम् अघोरः पातु मे सदा। शिरसः पादपर्यन्तम् सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः। पूर्वे बलविकरणो दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथो ह्युत्तरे मां मनोन्मनः। ऐशान्यामीश्वरः पायात् आग्नेयाम् अग्निलोचनः। नैरऋत्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः। ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः। दशदिक्षु सदा पातु महामृत्युञ्जयश्च माम्। रणे राजकुले द्यूते विषमे प्राणसंशये। पायात् ॐ जूं महारुद्रो देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायं सर्वेश्वरः पातु निशायां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोमयः। सर्वदा सर्वतः पातु ॐ जूं सः ह्रौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभम्। सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं। य इदं च पठेन्मन्त्री कवचं वार्चयेत्ततः। तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेद्युद्धं हत्वा शत्रूञ्जयं लभेत्। जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः। महाभये महारोगे महामारी भये तथा। दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात्। सर्वं तत्प्रशमं याति मृत्युञ्जय प्रसादतः। धनं पुत्रान् सुखं लक्ष्मीम् आरोग्यं सर्वसम्पदः। प्राप्नोति साधकः सद्यो देवी सत्यं न संशयः। इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु। गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत्। श्रीमहामृत्युञ्जय देवार्पणमस्तु। चन्द्रमण्डलमध्यस्थं रुद्रं भाले विचिन्त्यतम्। तत्रस्थं चिन्तयेत्साध्यं मृत्युं प्राप्तोऽपि जीवति। ॐ जूं सः हौं शिरः पातु देवो मृत्युञ्जयो मम। ॐ श्रीं शिवो ललाटं मे। ॐ हौं भ्रुवौ सदा शिवः। नीलकण्ठो वतान्नेत्रे कपर्दी मे वताच्छ्रुते। त्रिलोचनो वताद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटभृत् ओष्ठौ मे कृत्तिकाम्बरः। हनुं मे हाटकेशनो मुखं बटुकभैरवः। कन्धरां कालमथनो गलं गणप्रियोऽवतु। स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु। नखान्मे गिरिजानाथः पायादङ्गुलिसंयुतान्। स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम। कुक्षिं कुबेरवरदः पार्श्वौ मे मारशासनः। शर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु। शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पायात् ऊरू मेन्धकघातकः। जागरूको वताञ्जानो जङ्घे मे कालभैरवः। गुल्फौ पायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु। पादादिमूर्धपर्यन्तं अघोरः पातु मे सदा। शिरसः पादपर्यन्तं सद्यो जातो ममावतु। रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः। पूर्वे बलविकरणो दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथो ह्युत्तरे मां मनोन्मनः। ऐशान्यामीश्वरः पायात् आग्नेयाम् अग्निलोचनः। नैरऋत्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः। ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः। दश दिक्षु सदा पातु महामृत्युञ्जयश्च माम्। रणे राजकुले द्यूते विषमे प्राणसंशये। पायात् ॐ जूं महारुद्रो देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायं सर्वेश्वरः पातु निशायां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोमयः। सर्वदा सर्वतः पातु ॐ जूं सः ह्रौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभम्। सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं। य इदं च पठेन्मन्त्री कवचं वार्चयेत्ततः। तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेद्युद्धं हत्वा शत्रुञ्जयं लभेत्। जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः। महाभये महारोगे महामारी भये तथा। दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात्। सर्वं तत्प्रशमं याति मृत्युञ्जय प्रसादतः। धनं पुत्रान् सुखं लक्ष्मीम् आरोग्यं सर्वसम्पदः। प्राप्नोति साधकः सद्यो देवी सत्यं न संशयः। इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु। गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत्। श्रीमहामृत्युञ्जय देवार्पणमस्तु। चन्द्रमण्डलमध्यस्थं रुद्रं भाले विचिन्त्यतं। तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ॐ जूं सः हौं शिरः पातु देवो मृत्युञ्जयो मम। ॐ श्रीं शिवो ललाटं मे। ॐ हौं भ्रुवौ सदा शिवः। नीलकण्ठो वतान्नेत्रे कपर्दी मे वताच्छ्रुति। त्रिलोचनो वताद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटभृत् ओष्ठौ मे कृत्तिकाम्बरः। हनुं मे हाटकेशनो मुखं बटुकभैरवः। कन्धरां कालमथनो गलं गणप्रियोऽवतु। स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु। नखान्मे गिरिजानाथः पायादङ्गुलिसंयुतान्। स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम। कुक्षिं कुबेरवरदः पार्श्वौ मे मारशासनः। शर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु। शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पायात् ऊरू मेन्धकघातकः। जागरूको वताञ्जानो जङ्घे मे कालभैरवः। गुल्फौ पायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु। पादादिमूर्धपर्यन्तम् अघोरः पातु मे सदा। शिरसः पादपर्यन्तम् सद्यो जातो ममावतु। रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः। पूर्वे बलविकरणो दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथो ह्युत्तरे मां मनोन्मनः। ऐशान्यामीश्वरः पायात् आग्नेयाम् अग्निलोचनः। नैरऋत्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः। ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः। दशदिक्षु सदा पातु महामृत्युञ्जयश्च माम्। रणे राजकुले द्यूते विषमे प्राणसंशये। पायात् ॐ जूं महारुद्रो देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायं सर्वेश्वरः पातु निशायां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोमयः। सर्वदा सर्वतः पातु ॐ जूं सः ह्रौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभम्। सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं। य इदं च पठेन्मन्त्री कवचं वार्चयेत्ततः। तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेद्युद्धं हत्वा शत्रूञ्जयं लभेत्। जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः। महाभये महारोगे महामारी भये तथा। दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात्। सर्वं तत्प्रशमं याति मृत्युञ्जय प्रसादतः। धनं पुत्रान् सुखं लक्ष्मीम् आरोग्यं सर्वसम्पदः। प्राप्नोति साधकः सद्यो देवी सत्यं न संशयः। इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु। गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत्। श्रीमहामृत्युञ्जय देवार्पणमस्तु। चन्द्रमण्डलमध्यस्थं रुद्रं भाले विचिन्त्यतम्। तत्रस्थं चिन्तयेत्साध्यं मृत्युं प्राप्तोऽपि जीवति। ॐ जूं सः हौं शिरः पातु देवो मृत्युञ्जयो मम। ॐ श्रीं शिवो ललाटं मे। ॐ हौं भ्रुवौ सदा शिवः। नीलकण्ठो वतान्नेत्रे कपर्दी मे वताच्छ्रुते। त्रिलोचनो वताद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटभृत् ओष्ठौ मे कृत्तिकाम्बरः। हनुं मे हाटकेशनो मुखं बटुकभैरवः। कन्धरां कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु नखान्मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम कुक्षिं कुबेरवरदः पार्श्वौ मे मारशासनः शर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पायात् ऊरू मेन्धकघातकः जागरूकोऽवताञ्जानो जङ्घे मे कालभैरवः गुल्फौ पायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्तम् अघोरः पातु मे सदा शिरसः पादपर्यन्तम् सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः पूर्वे बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो ह्युत्तरे मां मनोन्मनः ऐशान्यामीश्वरः पायात् आग्नेयाम् अग्निलोचनः नैरऋत्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दशदिक्षु सदा पातु महामृत्युञ्जयश्च माम् रणे राजकुले द्यूते विषमे प्राणसंशये पायात् ॐ जूं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ॐ जूं सः ह्रौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभम् सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं य इदं च पठेन्मन्त्री कवचं वार्चयेत्ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेद्युद्धं हत्वा शत्रुञ्जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात् सर्वं तत्प्रशमं याति मृत्युञ्जय प्रसादतः धनं पुत्रान् सुखं लक्ष्मीम् आरोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवी सत्यं न संशयः। इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत्। श्रीमहामृत्युञ्जय देवार्पणमस्तु। चन्द्रमण्डलमध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ॐ जूं सः हौं शिरः पातु देवो मृत्युञ्जयो मम। ॐ श्रीं शिवो ललाटं मे। ॐ हौं भ्रुवौ सदा शिवः। नीलकण्ठो वतान्नेत्रे कपर्दी मे वताच्छ्रुति। त्रिलोचनो वताद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटभृत् ओष्ठौ मे कृत्तिकाम्बरः। हनुं मे हाटकेशनो मुखं बटुकभैरवः। कन्धरां कालमथनो गलं गणप्रियोऽवतु। स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु। नखान्मे गिरिजानाथः पायादङ्गुलिसंयुतान्। स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम। कुक्षिं कुबेरवरदः पार्श्वौ मे मारशासनः। शर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु। शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पायात् ऊरू मेन्धकघातकः। जागरूको वताञ्जानो जङ्घे मे कालभैरवः। गुल्फौ पायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु। पादादिमूर्धपर्यन्तम् अघोरः पातु मे सदा। शिरसः पादपर्यन्तं सद्यो जातो ममावतु। रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः। पूर्वे बलविकरणो दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथो ह्युत्तरे मां मनोन्मनः। ऐशान्यामीश्वरः पायात् आग्नेयाम् अग्निलोचनः। नैरऋत्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः। ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः। दशदिक्षु सदा पातु महामृत्युञ्जयश्च माम्। रणे राजकुले द्यूते विषमे प्राणसंशये। पायात् ॐ जूं महारुद्रो देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायं सर्वेश्वरः पातु निशायां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोमयः। सर्वदा सर्वतः पातु ॐ जूं सः ह्रौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभम्। सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं। य इदं च पठेन्मन्त्री कवचं वार्चयेत्ततः। तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेद्युद्धं हत्वा शत्रुञ्जयं लभेत्। जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः। महाभये महारोगे महामारी भये तथा। दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात्। सर्वं तत्प्रशमं याति मृत्युञ्जय प्रसादतः। धनं पुत्रान् सुखं लक्ष्मीम् आरोग्यं सर्वसम्पदः। प्राप्नोति साधकः सद्यो देवी सत्यं न संशयः। इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत्। श्रीमहामृत्युञ्जय देवार्पणमस्तु। चन्द्रमण्डलमध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत्साध्यं मृत्युं प्राप्तोऽपि जीवति। ॐ जूं सः हौं शिरः पातु देवो मृत्युञ्जयो मम। ॐ श्रीं शिवो ललाटं मे। ॐ हौं भ्रुवौ सदा शिवः। नीलकण्ठो वतान्नेत्रे कपर्दी मे वताच्छ्रुते त्रिलोचनो वताद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटभृत् ओष्ठौ मे कृत्तिकाम्बरः। हनुं मे हाटकेशनो मुखं बटुकभैरवः। कन्धरां कालमथनो गलं गणप्रियोऽवतु। स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु। नखान्मे गिरिजानाथः पायादङ्गुलिसंयुतान्। स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम। कुक्षिं कुबेरवरदः पार्श्वौ मे मारशासनः। शर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु। शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पायात् ऊरू मेन्धकघातकः। जागरूको वताञ्जानो जङ्घे मे कालभैरवः। गुल्फौ पायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु। पादादिमूर्धपर्यन्तम् अघोरः पातु मे सदा। शिरसः पादपर्यन्तं सद्यो जातो ममावतु। रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः। पूर्वे बलविकरणो दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथो ह्युत्तरे मां मनोन्मनः। ऐशान्यामीश्वरः पायात् आग्नेयाम् अग्निलोचनः। नैरऋत्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः। ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः। दशदिक्षु सदा पातु महामृत्युञ्जयश्च माम्। रणे राजकुले द्यूते विषमे प्राणसंशये पायात् ॐ जूं महारुद्रो देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायं सर्वेश्वरः पातु निशायां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोमयः। सर्वदा सर्वतः पातु ॐ जूं सः ह्रौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभम्। सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं। य इदं च पठेन्मन्त्री कवचं वार्चयेत्ततः। तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेद्युद्धं हत्वा शत्रूञ्जयं लभेत्। जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः। महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात्। सर्वं तत्प्रशमं याति मृत्युञ्जय प्रसादतः। धनं पुत्रान् सुखं लक्ष्मीम् आरोग्यं सर्वसम्पदः। प्राप्नोति साधकः सद्यो देवी सत्यं न संशयः। इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत्। श्रीमहामृत्युञ्जय देवार्पणमस्तु। चन्द्रमण्डलमध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत्साध्यं मृत्युं प्राप्तोऽपि जीवति। ॐ जूं सः हौं शिरः पातु देवो मृत्युञ्जयो मम। ॐ श्रीं शिवो ललाटं मे। ॐ हौं भ्रुवौ सदा शिवः। नीलकण्ठो वतान्नेत्रे कपर्दी मे वताच्छ्रुते। त्रिलोचनो वताद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटभृत् ओष्ठौ मे कृत्तिकाम्बरः। हनुं मे हाटकेशनो मुखं बटुकभैरवः। कन्धरां कालमथनो गलं गणप्रियोऽवतु। स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु। नखान्मे गिरिजानाथः पायादङ्गुलिसंयुतान्। स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम। कुक्षिं कुबेरवरदः पार्श्वौ मे मारशासनः। शर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु। शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पायात् ऊरू मेन्धकघातकः। जागरूको वताञ्जानो जङ्घे मे कालभैरवः। गुल्फौ पायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु। पादादिमूर्धपर्यन्तम् अघोरः पातु मे सदा। शिरसः पादपर्यन्तं सद्यो जातो ममावतु। रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः। पूर्वे बलविकरणो दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथो ह्युत्तरे मां मनोन्मनः। ऐशान्यामीश्वरः पायात् आग्नेयाम् अग्निलोचनः। नैरऋत्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः। ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः। दशदिक्षु सदा पातु महामृत्युञ्जयश्च माम्। रणे राजकुले द्यूते विषमे प्राणसंशये पायात् ॐ जूं महारुद्रो देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायं सर्वेश्वरः पातु निशायां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोमयः। सर्वदा सर्वतः पातु। ॐ जुं सः ह्रौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभम्। सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं। य इदं च पठेन्मन्त्री कवचं वार्चयेत्ततः। तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेद्युद्धं हत्वा शत्रुञ्जयं लभेत्। जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः। महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात्। सर्वं तत्प्रशमं याति मृत्युञ्जय प्रसादतः। धनं पुत्रान् सुखं लक्ष्मीम् आरोग्यं सर्वसम्पदः। प्राप्नोति साधकः सद्यो देवी सत्यं न संशयः। इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु। गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत्। श्रीमहामृत्युञ्जय देवार्पणमस्तु।